ปัญญา पुनराचम्य ॐ केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः। विष्णुसूत्राय श्रीधराय श्रीकेशापद्मनाभाय दामोदराय नमः। शङ्कर्षणावासुदेवा प्रद्युम्नानिरुद्धा पुरुषोत्तमालोचनाय कुबेन्द्राय श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमः। पूर्वोक्तयां विशेषविशिष्टायां यजमानस्य गोत्रः सात्विकुलगोत्रस्य नरसिंहोत्रामणेस्य वशाराणिनामधेयस्य सम्पत्कुमारनामधेयस्य ललितकुमारनामधेयस्य निशिकानामधेयस्य दहकुटुम्बस्य ममिडिपालगोत्रस्य कृष्णप्रसादनामधेयस्य श्रीसारिकानामधेयस्य शिवकृष्णकुमारनामधेयस्य दहकुटुम्बस्य मुन्नोळगोत्रस्य उदयशङ्करनामधेयस्य सुधाराणिनामधेयस्य मनुवेशनामधेयस्य हेमन्यानामधेयस्य दहकुटुम्बस्य ममिडिशुक्रगोत्रस्य शिवप्रसादनामधेयस्य इन्द्रानामधेयस्य दहकुटुम्बस्य भारद्वाजगोत्रस्य रमाकान्तशर्मनामधेयस्य गायत्रीनामधेयस्य कामाक्षीनामधेयस्य लास्यानामधेयस्य सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थम्।